ॐ ब्रह्मरूपमादिमध्यशेषसर्वभाषकम् भावषट्कहीनरूपनित्यसत्तमध्ययम् वङ्मनोति गोचरं च नेति नेति भावितम् तं नमामि देवदेव रामकृष्णमीश्वरम्। आदितेयविहरं सुरारिदैत्यनाशकम् साधुशिष्टकामदं महीषुभारहारकम् सत्मरूपतत्तकं युगे युगे च दर्शितम् तं नमामि देवदेव रामकृष्णमीश्वरम्। सर्वभूतशर्।